नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया। गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः। रामस्तु पुनरालक्ष्य नागरस्य जनस्य च। तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः। प्रविश्य तु महारण्यं रामो राजीवलोचनः। विराधं राक्षसं हत्वा शरभङ्गं ददर्शः। सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा। अगस्त्यवचनाश्चैव जग्राहैन्द्रं शरासनं। खड्गं च परमप्रीतः तूणी चाक्षय्यसायकौ। वसतस्तस्य रामस्य वने वनचरैः सह। ऋषयोभ्या।